श्रीकृष्णाय परब्रह्मणे नमः। जातस्य ध्रुवकुल एव तुंगकीर्तेः अंगस्य व्यजनी सुतस्सवेन नामा यद्दोष व्यथितमतिस्सराजवर्यः त्वत्पादे निहितमनावनं गतोभूत् पापोपीक्षितितलपालनाय वेनः पौराध्यैरुपनिहितकठोरवीर्यः सर्वेभ्यो निजबलमेव संप्रशंसन् भूचक्रेतवयजनान्ययं न्यरौत्सीत् संप्राप्ते हितकथनाय तापसौघे मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनायिवेनः तन्नाशात् खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदंगे त्यक्ताघे परिमथिता तथोरुदण्डात् दोर्दण्डे परिमथिते त्वमाविरासीः विख्यातपृथुरिति तापसोपदिष्टैः सूताध्यै परिणुतभाविभूरिवीर्यः वेनार्त्या कबलितसंपदं धरित्रीं आक्रान्तां निजधनुषा समामकार्षीः भूयस्तां निजकुलमुख्यवत्सयुक्तैः देवाध्यै समुचितचारुभाजनेषु अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्दं सुरभितनूमदूदुहस्त्वम् आत्मानं यजति मखैस्त्वयि त्रिधामन् आरब्धे शततमवाजि मेधयागे स्पर्धालुशतमख एत्यनीच वेषः हृत्वाश्वं तव तनयात् पराजितोऽभूत् देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौ तं मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवे क्रतोसमाप्तौ साक्षात्त्वं मधुरिपुमैक्षथा स्वयं स्वम् तद्दत्तं वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपदः कदापि देव सत्रस्थं मुनिनिवहं हितानिशंसन् ऐक्षिष्ठासनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखोदितं दधानः स्वात्मानं स्वयमगमो वनान्तसेवी तत्तादृक्पृथुवपुरीशसत्वरं मे रोगौघं प्रशमय वातगेहवासिन् श्रीकृष्णाय परब्रह्मणे नमः।